सर्वेभ्यः अस्माकं समासवर्गे भवतां सर्वेषां स्वागतम्। अस्माकं विषयः अस्ति उपपदसमासः इति। तर्हि तावता अत्र कानि सूत्राणि दृष्टानि इति चेत् वदः सुपि क्यप्ष इति सूत्रं दृष्टं। तत्र अनुपसर्गे सुबन्ते उपपदे वद धातुतः क्यप् प्रत्ययः भवति, यत् च भवति, विकल्पेन यत् भवति। ब्रह्मोद्यं ब्रह्मवद्यं, सत्योद्यं सत्यवद्यं, भुवो भावे इत्यत्र सुबन्ते उपपदे अनुपसर्गे भावे भूधातुतः क्यप् प्रत्ययः भवति। अतः ब्रह्मभूयं गतः, ब्रह्मत्वं गतः, अनन्तरं देवभूयं गतः, देवत्वं गतः। तत्र भूयम् इति देवभूयम् इति समासः, देवभूयम्। अनन्तरं हनस्तच इत्यत्र सुबन्ते उपपदे अनुपसर्गे भावे हन् धातुतः क्यप् प्रत्ययः भवति, तकारः अन्तादेशः च भवति। ब्रह्महत्या, स्त्रीलिङ्गे पदानि स्त्रीलिङ्गे सन्ति, ब्रह्महत्या, अश्वहत्या इत्यादीनि। तदनन्तरं तत्र राजसूयसूर्यमृषोद्यरुच्य कुप्य कृष्टपच्या व्यत्याः इति सूत्रं। तत्र तु निपातनम् अस्ति। समस्तपदानि राजसूयः, मृषोद्यः, कृष्टपच्याः, अव्यत्याः इति समस्तपदानि। तत्र निपातनमस्ति, अत्रापि क्यप् प्रत्ययः निपातनम्। तदनन्तरं पदास्वैरी बाह्यपक्ष्येषु इत्यत्र एतेषु अर्थेषु पद अस्वैरी, अस्वैरी इत्युक्ते किमस्ति, परतन्त्रः, बाह्य बहिः, पक्ष्य इत्युक्ते तस्मिन् पक्षे। पदे तु प्रगृह्यं पदम्, अवगृह्यं पदम्। अस्वैरी इत्यत्र गृहीतकाः, गृह्यकाः इत्युक्ते परतन्त्र गृह्यकाः शुकाः, अत्र समासः नास्ति। अनन्तरं बाह्यायां ग्रामगृह्या सेना इत्युक्ते ग्रामात् बहिः सेना, नगरगृह्या सेना, नगरात् बहिः सेना। पक्ष्ये इत्यत्र वसुदेवगृह्याः, अर्जुनगृह्याः इत्युक्ते अर्जुनस्य पक्षे इत्यर्थः, अर्जुनगृह्याः सेनाः इति वक्तुं शक्यते। अनन्तरम् अमावस्याद् अन्यतरस्याम् इत्यत्र अमाशब्दे उपपदे वस् धातुतः कालादिकरणे ण्यत् प्रत्ययः भवति। अत्र विकल्पेन रूपद्वयमस्ति, अमावस्य, अमावास्य। अमावास्य इति भवति, विकल्पेन अमावस्या इति अपि भवति। तदनन्तरम् आतश्चोपसर्गे इति सूत्रेण अकारान्तेभ्यः धातुभ्यः उपसर्गे उपपदे कप् प्रत्ययः भवति। अत्र उपसर्गः उपपदरूपेण वर्तते चेत् अकारान्ते धातुभ्यः, अकारान्तेभ्यः कप् प्रत्ययः भवति। प्रस्थः, सुग्लः, सुम्लः इत्यादीनि समस्तपदानि तत्र उपसर्गः दृश्यते, प्र इति, सु इति। आतश्च उपसर्गे अकारान्तेभ्यः धातुभ्यः उपसर्गे उपपदे कप् प्रत्ययः भवति इति, कप् प्रत्ययः भवति इति स्मर्तव्यम्। उपसर्गे उपपदे अकारान्तेभ्यः कप् प्रत्ययः। अकारान्तेभ्यः तत्र बहूनि सूत्राणि सन्ति, अतः उत्सर्गः, अपवादः इति तत्र चिन्तनार्थं केन सूत्रेण किं भवति इति किञ्चित् ज्ञातव्यं। तदनन्तरम् इदानीम् अग्रिमसूत्रमपि आकारान्तेभ्यः एव। पाग्राद्मा धेत् दृशः इति सर्वे तत्र पाग्राद्मा इति अकारान्तदातवः। तेभ्यः धातुभ्यः उपसर्गे उपपदे शप्रत्ययः भवति। अकारान्तेभ्यः धेत् दृश् इति तु भिन्नः धातुः, परन्तु पाग्राद्मा इति पूर्वेण सूत्रेण एव कप् प्रत्ययः भवितुमर्हति। तथापि अत्र सूत्रं कृतं, यतोहि श प्रत्ययः अस्ति चेदेव पा इत्यस्य स्थाने पिब इति आदेशः भवति। यदि क प्रत्ययः अस्ति तदानीम् आदेशः न भवति, अतः उत्पिबत इति रूपं न लभ्यते, उत्पिबः इति रूपं न लभ्यते तत्र, यतोहि पा तथैव तिष्ठति। क प्रत्ययः अस्ति चेत् पाग्राद्मा दान् दृश्येत् इति सूत्रेण आदेशः न भवन्ति, शितिपरे एव भवति, अतः श प्रत्ययस्य आवश्यकता वर्तते। तर्हि अत्रापि आकारान्तदातवः बहवः दृश्यन्ते। उत्पिबः, विपिबः, विजिग्रः, उद्धमः, विधमः, उद्धयः, विधयः, उत्पश्यः, विपश्यः इति। उपसर्गः भवेत् एव इति नियमः नास्ति इति केचन वैयाकरणाः वदन्ति। ओके, जिग्रतेः संज्ञायां प्रतिषेधो वक्तव्यः। तर्हि तत्र एकं वार्तिकमस्ति, संज्ञायाम् अस्ति चेत् तत्र प्रत्ययः शप्रत्ययः न भवति, तत्र उत्सर्ग कप्रत्ययः एव भवति।
इत्युक्ते ग्राधातुः जिघ्रते इति तत्र ग्राधातुः वर्तते। अस्तु, तदनन्तरम् अत्र विशिष्टं सूत्रमस्ति कर्मणि अण् इति उत्सर्गसूत्रमस्ति। कर्मणि उपपदे धातुभ्यः अण् प्रत्ययः भवति। तर्हि कर्म नाम किम् इति अस्माभिः दृष्टं, विकार्यं प्राप्यं निर्वर्त्यम् इति सर्वं दृष्टं। तत्र तर्हि कर्मणि उपपदे धातुतः अण् प्रत्ययः भवति। कुम्भकारः, काण्डलावः, शरलावः, वेदाध्यायः इत्यादिकं। तत्र अण् प्रत्ययः यदा भवति तत्र किं भवति इति चेत् स्त्रीलिङ्गे नी प्रत्ययः भवति। अण् इति विधीयते चेत् तत्र स्त्रीलिङ्गे नी प्रत्ययः भवति। तत्र टिड्ढाणै इति सूत्रेण तिडादिभ्यः प्रातिपदिकेभ्यः स्त्रियां नीप् प्रत्ययः भवति। तर्हि ताप् प्रत्ययस्य अपवादः। अनन्तरं तत्र शीलकामी आचारिभ्यः न पूर्वपदप्रकृतित्वम् इति। अत्र एतेभ्यः यदा स्वभावः वर्तते, एतादृशस्वभावः मांसस्य भक्षणं यः स्वभावतः करोति, तदानीं तत्र न अत्र स्वभावतः इति नास्ति। शीलः इत्येव स्वभावः। शीलः इति स्वभावः, कामः इच्छा, भक्ष्यः इति भक्षणम्, आचर इति आचारः। तर्हि एतेभ्यः धातुभ्यः कर्मणि उपपदे न प्रत्ययः भवति। पूर्वपदस्य स्वरः मूलरूपेण एव तिष्ठति। तर्हि स्वरार्थम् अत्र वार्तिकस्य रचना अस्ति। यदि एतानि उपपदानि सन्ति तत्र कर्मणि अण् इत्यनेन अण् एव स्यात्, परन्तु अण् अस्ति चेत् तत्र स्त्रीलिङ्गे नी प्रत्ययः भवति, परन्तु न प्रत्ययः अस्ति चेत् स्त्रीलिङ्गे टाप् एव भवति। मांसशीला इति अस्ति, न तु शीली। यदि अण् प्रत्ययः उत्सर्गेण अण् प्रत्ययः भवति तदानीं तत्र नी प्रत्ययः भवति। अत्र तु मांसशीला इति अस्ति। तर्हि क्षमिभ्यां चेति वक्तव्यं। तर्हि एतेभ्यः अपि तत्र एवमेव अणप्रत्ययः भवति। अत्रापि तत्र स्त्रीलिङ्गे रूपं यदि अण् प्रत्ययः भवति चेत् स्त्रीलिङ्गे भिन्नरूपं भवति, दीर्घ इकारान्तरूपं भवति। परन्तु सुखप्रतीक्षा इति आकारान्तरूपं तत् प्राप्तुं तत्र वार्तिकस्य आवश्यकता अस्ति। ह्वा वामश्च इति सूत्रं। तर्हि अत्र ह्वा वा अनन्तरं मा इति आकारान्तदातवः पूर्वम् आतश्च उपसर्गे इत्यत्र आकारान्तेभ्यः उपसर्गे उपपदे कप्रत्ययः इति उक्तं। तर्हि अत्र तु उपसर्गे उपपदे इति नास्ति, अत्र कर्मणि उपपदे। कर्मणि उपपदे इत्यनेन कर्मण्यण् इत्यनेन भवितुम् अर्हति अण् प्रत्ययः। तर्हि किमर्थम् इदं सूत्रं रचितम् इति चेत् अत्र कस्य अपवादः इति दत्तमस्ति। आतश्च उपसर्गे इत्यनेन उपसर्गे उपपदे वर्तते चेत् तत्र कप्रत्ययः भवति, परन्तु अत्र उपसर्गः नास्ति। उपसर्गः तु नास्ति अत्र कर्मणि उपपदे अण् प्रत्ययः एव भवति। कर्मणि अण् इत्यनेन एव सूत्रेण एव प्राप्तं खलु। तर्हि किमर्थम् इदं सूत्रं रचितम्? कारणि आकारान्त सन्ति। द्वयोः प्रसक्तिः अस्ति। तत् किं द्वयोः किं कर्मणि अण् अपि आतश्च उपसर्गे तस्य प्रसक्तिः भवति द्वयोः। आतश्च परन्तु आतश्च उपसर्गे इत्यत्र तु कर्मणि उपपदे इति न उक्तं खलु, उपसर्गे उपपदे इति उक्तं खलु। आम्, तर्हि आतश्च उपसर्गे इत्यस्य प्रसक्तिः कथम् अत्र? तस्य अनन्तरम् आतो अनुपसर्गे अस्ति। तत्र आतोनुपसर्गे, अत्र आतश्च उपसर्गे इति न लेखनीयम्। आतोनुपसर्गे इत्यनेन आकारान्तेभ्यः अनुपसर्गे उपपदे कर्मणि उपपदे अस्ति खलु। तत्रापि कर्मणि उपपदे आतोनुपसर्गे तत्र सूत्रसङ्ख्या अपि च सूत्रं समीकरणीयम्। आतोनुपसर्गे इत्यनेन कप्रत्ययः भवेत्, परन्तु अत्र अण् एव इष्यते इति कृत्वा अण् प्रबाद्य आतोनुपसर्गे इत्यनेन कप्रत्ययः भवेत्। तत् प्रबाद्य अत्र पुनः अण् विधानम् इति कृत्वा सूत्रं रचितम्।
तर्हि स्वर्गह्वायः तन्तुवायः धान्यमायः इति रूपाणि तस्य अग्रे अस्ति सूत्रम् आतोनुपसर्गे कः इति सूत्रम् अनेन सूत्रेण अकारान्तेभ्यः अनुपसर्गेभ्यः कर्मणि उपपदे कप्रत्ययः भवति अणः अपवादः तर्हि अनेन सूत्रेण एव सर्वेषाम् आकारान्तानां कर्मणि उपपदे व्यवहारः भवितुमर्हति अनुपसर्गे तथापि तत्र ह्वा वामश्च इत्यत्र नूतनसूत्रं रचितं किमर्थम् इति चेत् तत्र कप्रत्ययं प्रबाद्य अण् प्रत्ययः भवति अण् प्रत्ययः भवति चेत् तत्र स्त्रीलिङ्गे तन्तुवायी धान्यमायी स्वर्गह्वायी इति रूपाणि लभ्यन्ते यदि कप्रत्ययः एव भवति तदानीं तु एतादृशरूपाणि ह्वायः इति रूपमपि न लभ्यते स्वर्गह्वः इति रूपं लभ्यते स्वर्गह्वः तन्तुवहः धान्यमहः इति रूपाणि लभ्यन्ते परन्तु तादृशरूपाणि भिन्नरूपाणि इष्टानि अपि च स्त्रीलिङ्गे अपि भिन्नरूपं लभ्यते तदनन्तरं तद् आतोनुपसर्गे इति यत्र तु आकारान्तेभ्यः धातुभ्यः अनुपसर्गेभ्यः कर्मणि उपपदे कप्रत्ययः भवति इति अस्ति तर्हि धनं ददाति धनदः गां ददाति गोदः कम्बलं ददाति कम्बलदः इत्यादिकम् अस्ति तत्र तदनन्तरं सुपिस्तः इति सूत्रम् अस्माभिः दृष्टं तत्र सुपिस्तः इत्यत्र सुबन्ते उपपदे स्थाधातुतः अत्र कप्रत्ययः भवति सा इत्यपि आकारान्तधातुः अनन्तरं अत्र योगविभागः इति उक्तं सुबन्ते उपपदे आकारान्तेभ्यः धातुभ्यः सर्वेभ्यः आकारान्तेभ्यः धातुभ्यः कप्रत्ययः भवति इति अत्र उक्तं तर्हि अत्र इत्युक्ते अत्र इदं सूत्रं नास्ति चेत् अत्र किं भवति सामान्यतया आकारान्तेभ्यः धातुभ्यः सुबन्ते उपपदे किं भवति आतश्च उपसर्गे इत्यनेन उपसर्गे उपपदे कप्रत्ययः भवति खलु अनन्तरं तत्तु आतोनुपसर्गे तत्र तु कर्मणि उपपदे इति अस्ति इति कृत्वा अत्र आतश्च उपसर्गे इत्यनेन उपसर्गे उपपदे कप्रत्ययः भवति परन्तु अत्र उपसर्गः न इष्यते अत्र तु सुबन्ते उपपदे उपसर्गः न इष्यते अत्र सुबन्ते उपपदे इति कृत्वा सर्वेभ्यः आकारान्तेभ्यः धातुभ्यः तत्र कप्रत्ययः भवति अपि च तत्र कर्तरि भवति वा भावे भवति वा इत्यपि विषयः अस्ति अत्र एतादृशयोगविभागेन उपपदपि न भवेत् यथा आतो अनुपसर्गे क अस्ति तदपि कर्मणि उपपदं न स्यात् आमां कर्मणि उपपदमपि नास्ति केवलं सुबन्ते उपपदे आतोनुपसर्गे इत्यस्य प्रसक्तिः अपि नास्ति अत्र यतोहि कर्मणि उपपदे इति नास्ति तर्हि तत्र सुबन्ते उपपदे आकारान्तेभ्यः कप्रत्ययः इष्यते इति कृत्वा तत्र नूतनसूत्रं रचितं तर्हि अत्र भागद्वयमस्ति सुबन्ते उपपदे स्थाधातुतः कप्रत्ययः सुबन्ते उपपदे सर्वेभ्यः आकारान्तेभ्यः कप्रत्ययः तर्हि न केवलं कर्त्रार्थे प्रयोगः परन्तु भावार्थे अपि प्रयोगः लभ्यते यथा तत्र आकूनाम् उत्थानम् इत्यत्र आकूतः इति कर्त्रार्थे अपि भवति भावार्थे अपि भवति तदनन्तरं तुन्दशोकयोः परिमृजापनुदः तर्हि तुन्द इत्युक्ते अलसः तत्र तुन्दः इत्युक्ते वस्तुतः अलसः इति न तुन्दः इत्युक्ते उदरं शोकः इत्युक्ते तत्र किमस्ति वेदना तर्हि एतयोः उपपदयोः परिमृज् धातुतः तुन्द इत्यस्य परिमृज् इत्यनेन शोक इत्यस्य अपनुद इत्यनेन तर्हि तुन्दपरिमृजः इत्यत्र अलसः पुरुषः इत्यर्थः शोकापनुदः इत्यत्र दुःखम् अपनुदः इति दुःखं दूरीकरोति इत्यर्थः एतयोः अर्थयोः एव अत्र कप्रत्ययः भवति तर्हि अणः अपवादः कर्मण्यण् इत्यस्य अपवादः अस्ति
अनेन अत्र कप् प्रत्ययः भवति। एतादृश अर्थः नास्ति चेत् तत्र अण् प्रत्ययः एव भवति। तदनन्तरं तत्र प्रेदाज्ञः, अत्र तस्मिन्नेव पूर्वस्मिन् तत्र बहूनि उदाहरणानि सन्ति। सुखस्य आहर्ता, सुखापनुदः, तदनन्तरम् एकं वार्तिकमपि अस्ति, मूलविभुजादिभ्यः उपसंख्यानम् इति अन्यानि पदानि अपि सन्ति। तेषामपि न केवलं तुन्द परिमृज, अन्यानि पदानि अपि सन्ति। तदानीमपि कप्रत्ययः भवति। विभुजः रथः, नखमुचानि धनुंषि इत्यादीनि विशिष्टप्रयोगाः अपि सन्ति। कौ मोदते कुमुदं, काकं गूहन्ति इति काकगुहाः पिलाः इति अस्ति। तदनन्तरं प्रेदाज्ञः, इदानीं प्र उपसर्गे उपसर्गः वर्तते। उपसर्गः प्र उपसर्गसहितः दाधातुः, प्र उपसर्गसहितः ज्ञाधातुः। तदानीं तत्र कर्मणि उपपदे एतेभ्यः धातुभ्यः कप्रत्ययः भवति। अत्र तु धातुः उपसर्गसहितः अस्ति, प्र इति उपसर्गसहितः अस्ति। यदि प्र उपसर्गः नास्ति चेत् कर्मण्यन् इत्यनेनैव कार्यं भवितुम् अर्हति, अण् प्रत्ययः भवितुम् अर्हति। परन्तु अत्र धातुः उपसर्गसहितः, प्र उपसर्गसहितः अस्ति। प्रेणोपसृष्टात् इति प्र उपसर्गसहितः दाधातुः ज्ञाधातुः अकारान्तधातुद्वयं, तत्रापि कप्रत्ययः भवति। सर्वं प्रददाति इति सर्वप्रदः, पन्तानं प्रजानाति इति पतिप्रज्ञः, वन हू नोस् द वे पर्फेक्ट्लि, ओके इति अस्ति। तर्हि इदानीम् अग्रिमं सूत्रमपि अस्माभिः दृष्टं, समीक्यः इत्यत्र सम्पूर्वात् क्या धातुतः कर्मणि उपपदे कप्रत्ययः भवति। क्या इति धातुः, तत्र क्या इति वस्तुतः आदेशः अस्ति। सक्षिङ् धातोः क्या आदेशः भवति। गां च संचष्टे इति गोसङ्ख्यः, तत्र चक्षुधातोः स्थाने चष्टे इत्यत्र चक्षुधातोः स्थाने क्या आदेशः, अतः सम् उपसर्गपूर्वकः क्या। अनन्तरं तत्र कप्रत्ययः भवति। क्या योगः क इत्यत्र आ एव अवशिष्यते। क्या इत्यत्र आ इति अस्ति, तत्र आकारस्य लोपः भवति। संख्ययोगः क इति अवशिष्यते। न, तत्र आ इति यदा अस्ति, संख्यः इति रूपं कथं लभ्यते, तत्र संख्या योगः क, आकारस्य लोपः, आतुलोप इति च इत्यनेन आकारस्य लोपः, अनन्तरं क योगे संख्यः इति रूपं लभ्यते। आतुलोप इति च इत्यनेन भवति। क इति कित् अस्ति, आर्धधातुकप्रत्ययः, अजादि आर्धधातुकप्रत्ययः इति कृत्वा आकारस्य लोपः। अस्तु, इति एतावता अस्माभिः प्राप्तम्। इदानीं गापोष्टक् इति सूत्रमस्ति। गापोष्टक् इति सूत्रम् इदानीं पठामः। तर्हि कः पठति इति पश्यामः। प्रेदाज्ञः इति भवति अभवत् वा? प्रेदाज्ञः इति नास्ति किल? न, किमस्ति? प्रेदाज्ञः इति सूत्रं तु वयम् अस्माभिः पठितं वा? न जानामि। गतवर्षे पठितं भगिनि। गतवर्षे पठितं, गतकक्षा पठितं वा? अस्तु, आमां पठितं खलु? भवत्येव पठितवती भगिनि। आं सत्यं, भवत्येव पठितवती। आमाम्, अधुना एव पन्थानं प्रजानाति। अस्तु, सरला भगिन्याः मेमरी बहु सम्यक्। श्रुतवती इदानीं कुत्रचित् तत्र दोषः आसीत्, अहं कुत्र इति स्मरामि। तत्र बहूनि सूत्राणि सन्ति। आतोनुपसर्गे इति लेखनीयम् एकत्र। तोनु ओके, इदानीं तत्र सूत्रमस्ति गोपोष्टक् इति सूत्रं। तत्र किं विजयलक्ष्मी भगिनी पठितुम् इच्छति वा, आरब्धुम् इच्छति वा? भगिनी, एकः संशयः अस्ति, पृच्छामि वा? आमामां भगिनी, पृच्छतु।
तत्र तन्तुवायः इति अस्ति किल, तत्र स्त्रीलिङ्गे तन्तुवायी इति भवति इति उक्तं वा? इति मया तदानीं तत्र एव चिन्तं शिष्टप्रयोगः अस्ति वा इति द्रष्टव्यं भगिनि। यतोहि अत्र पश्यतु, अत्र प्रत्ययः अन्ततो गत्वा अण् एव भवति खलु, तर्हि नीप् भवति इति। अस्तु, ढाणे इति सूत्रेण नीप् भवति इति कृत्वा वायि इति मया उक्तं, परन्तु तादृशप्रयोगः लोके अस्ति वा इति एकवारं द्रष्टव्यं तावदेव। इत्युक्ते अत्र सर्वत्र एवमेव तादृशप्रयोगः अस्ति चेत् भवितुमर्हति, तादृशप्रयोगः अस्ति वा इति एकवारं पश्यतु। आं भगिनि, धन्यवादः। अत्र सर्वत्र एवमेव, इत्युक्ते काव्येषु कुत्रचित् एतादृशप्रयोगः अस्ति वा इति द्रष्टव्यं, तदानीमेव अग्रे व्यवहर्तुं शक्यते लोके। अस्तु, तर्हि विजयलक्ष्मी भगिनी आरब्धुं, तत्र किम् अस्ति, सामगी इति पर्यन्तं पठतु। कापोष्टक इति भवेत् इदानीं। कापोष्टक इति उक्तं खलु मया, कापोष्टक इति न वा, मया तदेव उक्तं खलु। विजयलक्ष्मी भगिनी अस्ति वा न वा? न श्रूयते भगिनी, किमपि न श्रूयते। कुत्र अस्ति भवती? अस्तु, अनिमा भगिनी पठतु। आं भगिनि, गोपोष्टक कर्मण्यनुपसर्गः इति वर्तते। गायतेः पिबतेश्च धातोः कर्मणि अनुपसर्गः इति न, कर्मणि अनुपसर्गः, कर्मणि अनुपसर्गे इति वर्तते। कर्मण्यनुपसर्गे इत्युक्ते कर्मणि अनुपसर्गे इति वर्तते। गायतेः पिबतेश्च धातोः कर्मण्युपपदे अनुपसर्गे टक् प्रत्ययो भवति। कस्यापवादः? आतूनुपसर्गे कः इत्यस्य। करेक्ट्। शक्रं गायति शक्रगः, one who sings praises of Indra, shakragi. स्त्रीलिङ्गे। अहं तस्य विवरणं किञ्चित् ददामि। गायतेः पिबतेः च धातुः इत्युक्ते गै धातुः अपि च पा धातुः अस्ति, तस्य योगे कर्मणि उपपदे अनुपसर्गे टक् प्रत्ययः भवति। पूर्वं वयम् उक्तवन्तः पा धातु इति आकारान्त धातुः अस्ति, अतः सुबन्धम् इति अस्ति चेत्, उपसर्गः न सुपि, सुबन्तम् अस्ति चेत् तत्र कः प्रत्ययः भवति, आतो अनुपसर्गे कः इत्यनेन। परन्तु इदानीम् उक्तमस्ति कर्मणि उपपदे टक् प्रत्ययः भवति इति। उदाहरणमस्ति शक्रं गायति इति, शक्र गः, स्त्रीलिङ्गे शक्रगी इति भवति इति चिन्तयामि। आतो लोभ तावदेव अस्ति अत्र भगिनी। कर्मणि उपपदे अनुपसर्गे टक् प्रत्ययः, तर्हि वस्तुतः तु कर्मणि उपपदे अण् प्रत्ययः एव भवेत् खलु। आतोनुपसर्गे न, कर्मणि अण् इत्यनेन अण् भवेत् खलु मूलतः। तत् प्रबाद्य आतोनुपसर्गे कः, अनुपसर्गे कर्मणि आकारान्तेभ्यः कः कप्रत्ययः, पुनः तदपि प्रबाद्य गायतेः पिबतेः धातुः अनुपसर्गे टक् प्रत्ययः स्वप्रबाद्य इति। अत्र पश्यतु, अत्र एते सर्वे प्रत्ययाः समानाः खलु। आमामाम्, अतः एव तदेव भवति, एकं रूपम् एकमेव भवति, तत्र विकल्पः इति नास्ति। इदानीं मम ध्वनिः वा? टक् इति अनुपसर्गे टक् प्रत्ययः न श्रूयते भगिनि, पुनः वदतु।
अनुपसर्गे टक् प्रत्ययः आगमः वा? प्रत्ययविधानं टक् प्रत्ययः भवति, आगमः नास्ति। धातुभ्यः प्रत्ययस्य विधानं कर्मणि उपपदे शक्रम् इति कर्मपदं, गै इति धातुः, गा धातुः, गा धातुतः टक् प्रत्ययस्य विधानं शक्रं योगः गा इत्यस्य आदेशोपदेशे स्थिति इत्यनेन गा इति भवति, गायोगः टक्, गायोगः टक्, गा इत्यत्र आकारस्य लोपः अतुलोप इति च, अतः शक्रगः। अस्तु। अण्प्रत्ययः अस्ति चेत् तत्र आकारस्य लोपः न भवति खलु। अण् अस्ति चेत् आतुलोप इति च इत्यस्य कार्यं न भवति, यतोहि किति एव भवति आकारस्य लोपः। अण् अस्ति चेत् किति नास्ति इति कृत्वा आकारस्य लोपः न भवति, आकारस्य लोपः अपेक्षितः इति कृत्वा अत्र टक् प्रत्ययस्य योजनं। टक् प्रत्ययेन स्त्रीलिङ्गे शक्रे घी इति रूपं लभ्यते। अस्तु। स्त्रीलिङ्गे तत्र दीर्घं सूत्रमस्ति आतुलोप। अग्रे अपि पठतु भगिनि, तत्र किमस्ति अग्रे पठतु। आम्, आतुलोपः इति च इति अजादौ आर्धधातुके किमिति च आकारान्तस्य अङ्गस्य लोपो भवति। यदा इडागमः भवति अजादि, अत्र दलद्वयम् अस्ति, दलद्वयम् इति अजादि आर्धधातुके क्निति, इति क्निति अजादि आर्धधातुके क्निति। तत्र आकारान्तस्य अङ्गस्य लोपः भवति इति सूत्रमस्ति। तर्हि टक् प्रत्ययः भवति चेत् तत् आर्धधातुकः अस्ति, क अस्ति, अतः किङ्मिति इति अस्य अपि योगः अस्ति। अजादि अपि अस्ति, अट्टा गच्छति तर्हि आ एव तिष्ठति, अतः अजादिः अपि अस्ति। तर्हि आकारान्त अङ्कस्य लोपः भवति इति उक्तमस्ति। अतः एव शक्र गा इति न भवति, शक्रगः इति भवति इति वा? आतुलोप इति च इत्यनेन आकारस्य लोपः भवति इति कृत्वा शक्रगा इति रूपं न लभ्यते, शक्रगः। शक्रग एव तिष्ठति, तदनन्तरम् आ इति योजयित्वा शक्रगः इति भवति। आ इति योजयित्वा कुत्र अस्ति आ? टक् इत्यस्य न तु आ इति भवति। तावदेव। तदनन्तरं किमस्ति तत् टित् ठ अण् अञ् द्वै टिड्ढाण, टिड्ढ डकारान्तः, अण् प्रत्ययः, अय द्वयसच् दग्नच् मात्रच् तयप् टक् टै कै क्वरप्। एतत्तु टङ्ग् ट्विस्टर् अस्ति। टित् ठ अण् अञ् द्वयसच् दघ्नच् मात्रच् तयप् ढक् ढञ् कञ् क्वरप् पः। टित् शब्दाः ढकारादिप्रत्ययान्तशब्दाः तथा च अण् अञ् द्वयसच् दघ्नच् मात्रच् तयप् ढक् ठक् ठञ् कप् क्वरप् एतेषु कश्चन प्रत्ययः यस्य शब्दस्य अन्ते विद्यते तस्मात् स्त्रीत्वं द्योतयितुं नी प्रत्ययः भवति।
अतः एव शक्रगी इति रूपं प्राप्तं शक्रगः इति पुल्लिङ्गे शक्रगी इति ङी प्रत्ययः भवति अतः शक्रगी एवं तक् इति किम् अस्ति अत्र तिड्ढाण इति सूत्रस्य प्रसक्तिः कथम् अल्ल सोरि तक् इति अहं कुत्र आगतम् तित् अस्ति किल तित् तित् तकारः इत्यस्य सः तित् अस्ति आमां प्रथममेव अस्ति तदर्थं मया पृष्टम् अहम् अन्य तत्र एव चयनं करोति अस्तु धन्यवादः सामं गायति इति सामगः भवति स्त्रीलिङ्गे सामगी इति भवति सम्यक् सम्यक् अस्तु तर्हि सूत्रं स्पष्टमस्ति खलु तत्र कर्मणि उपपदे अनुपसर्गे गायतेः गा धातुः इत्युक्ते गै धातुः पा धातुः एतेभ्यः तक् प्रत्ययः भवति इति तत्र कस्य अपवादः कः प्रत्ययस्य अपवादः शक्रं गायति इत्युक्ते अत्र पश्यामः चेत् कर्मणि अण् इति उत्सर्गसूत्रेण भवितुमर्हति परन्तु अण् भवति चेत् इष्टरूपं न लभ्यते शक्रगा इति रूपं लभ्यते अतः शक्रगः इत्युक्ते आकारान्तरूपं लभ्यते चेत् तत्र कश्चन भ्रमः भवति तत्र स्त्रीलिङ्गपदम् अस्ति वा इति सामान्यतया संस्कृतभाषायाम् आकारान्तानां स्त्रीलिङ्गत्वम् अस्ति खलु रमा लता इति तर्हि अत्र शक्रगा इति अस्ति चेत् कश्चन क्लेशः भवति तदर्थं तत्र ह्रस्वत्वमेव रूपमस्ति लोके अतः शक्रगः इति अस्ति शक्रगी समं गायति इति सामगः सामगी इति अस्ति तर्हि इदानीम् अग्रे विजयलक्ष्मी भगिनी पठति वा अस्ति वा भवती न श्रूयते न श्रूयते भगिनी किमपि न श्रूयते गच्छतु गत्वा पुनः आगच्छतु न श्रूयते अस्तु तत्र वंशी भगिनी पठतु आं भगिनि नमस्कारः नमस्कारः सुराशीध्वो पिबतेरिति वक्तव्यम् वार्तिकस्य प्रयोजनं सुराशीध्वोः पिबतेरिति वक्तव्यम् सुराशीध्वोः अस्तु वार्तिकस्य प्रयोजनं ताच्छील्ये अर्थे पाघ्राध्माधेत् दृशः शः इत्यनेन प्राप्तं श प्रत्ययं बाधित्वा सुरा तथा शीधु उपपदद्वये पा धातोः कप् प्रत्ययस्य विधानम् सुरां पिबति इति सुरापः ए लिक्विड ड्रिंकर् सुरापी लिक्वर् ड्रिंकर् लिक्विड नास्ति लिक्वर् लिक्विड उक्तवती क्षम्यतां लिक्कर् ड्रिंकर् शीतं पिबति इति शीदुपः मया लिक्कर् न पिबति अस्तु शीतं पिबति इति शीदुपः रम् ड्रिंकर् शीदुपी स्त्रीलिङ्गे अस्ति अस्तु स्त्रीलिङ्गशब्दः अपि अस्ति तत्रापि वा अस्तु अधुना तु वर्तते परन्तु पूर्वमपि स्त्रीलिङ्गशब्दः उक्तम् अस्तु पूर्वमपि पीतवन्तः स्यात् न जानामि अधुना तु बहुत्र दृश्यते परन्तु पूर्वमपि स्युः ताच्छील्ये अर्थे इत्युक्ते ताच्छील्ये वार्तिकमस्ति सुराशीध्वोः पिबतेरिति वक्तव्यं सुरा अपि च शीधु उपपदं द्वयोः कृते एतत् वार्तिकं रचितमस्ति एते द्वे शब्दे पा धातुतः यथा भवन्ति तत्र कप् प्रत्ययस्य विधानं भवति इति वार्तिकस्य अर्थः अस्ति ताच्छील्ये इत्युक्ते तत्र शीलं यस्य अस्ति इत्युक्ते तत्र तेषां प्रवर्तनम् एवम्
अस्ति इति एकं सूत्रमपि अस्ति ताच्छील्यार्थे इति विस्मृतवती भगिनी तत्र यस्य किं वदामि तत्र हेबिट् आफ् ड्रिङ्किङ्ग् इति वदामि वा तत्र ताच्छील्ये इत्युक्ते भगिनी मम ध्वनिः श्रूयते वा अधुना श्रूयते ताच्छील्ये इत्युक्ते मध्ये भवत्याः ध्वनिः न श्रुतः एवं वा अस्तु पुनः वदामि भगिनि शीधु क्षम्यतां सुरा अपि च शीधु इति द्वे पदे उपपदे यदि भवतः तस्मात् यदि पाधातोः विधानमस्ति पाधातुतः तत्र कप् प्रत्ययस्य विधानं भवति इति वार्तिकस्य अर्थः अस्ति पाघ्राध्माधेट् दृशः शः इत्यनेन पाधातुतः श प्रत्ययः प्राप्तः अस्ति परन्तु श प्रत्ययं बाधित्वा एतत् वार्तिकं कार्यं करोति अतः तत्र टक् प्रत्ययस्य विधानं भवति ताच्छील्ये अर्थे इत्युक्ते तत्र तेषां प्रवर्तनम् इति वदामि वा किं वदामि हेबिट् इति वदामि वा किं वदामि भगिनी तत्र स्वभावः अस्तु समीचीनम् अतः तत्र सुरां पिबति इति सुरापः इति अस्ति सुरां पिबति पाधातुतः यदा टक् प्रत्ययः विधानं भवति तत्र अत्र टक् प्रत्ययस्य विधानं नास्ति खलु कप् प्रत्ययस्य क्षम्यताम् अहं तत्र तत् टक् इति पश्यन्ति अस्ति क्षम्यतां क प्रत्ययः भवति अतः एव तत्र पित् नास्ति ककारः इत्युक्ते अत्रापि कर्मणि उपपदे पिब पाधातुतः टक् प्रत्ययः भवेत् खलु अत्रापि परन्तु अत्र बहूनि सूत्राणि सन्ति खलु अत्र पाग्राद्मादृशः इति सूत्रेण तत्र तु न एकक्षणं तत्र पाग्राद्मादृशः इति सूत्रस्य अत्र प्रसक्तिः एव न भवति यतोहि तत्र पादिभ्यः धातुभ्यः उपसर्गे उपपदे इति उक्तम् अत्र उपसर्गे उपपदे इति नास्ति खलु अतः पाग्र इति अत्र तथा न लेखनीयं तत्र इत्युक्ते अत्र वार्तिकस्य प्रयोजनं किम् इति चिन्तनीयम् इत्युक्ते सुराशीद्वोः इत्यपि कर्मणि एव अस्ति कर्मणि उपपदे अत्रापि टक् प्रत्ययः एव भवेत् परन्तु अत्र टक् प्रत्ययः भवति चेत् तत्र सुरापः इति रूपं लभ्यते वा टक् प्रत्ययः भवति चेत् सुरापः इति रूपं लभ्यते अनन्तरं सुरापि इति रूपमपि लभ्यते परन्तु तर्हि किमर्थं वार्तिकं रचितं ताच्छील्ये अर्थे नास्ति तनु तत्तु पूर्वं यत् सूत्रमस्ति टिट्ठाने इति सूत्रे अपि तत्र निप् प्रत्ययः भवति सुरापि इति रूपं लभ्यते किल यदि टक् प्रत्ययस्य विधानं भवति कायके इति पदस्य धातोः भगिनी श्रूयते वा आमाम् इदानीं श्रूयते पा धातु पिब इति आदेशः भवति स्म खलु शः इति परन्तु तत्र तु किमस्ति उपसर्गे उपपदे अस्ति अत्र तु उपसर्गे उपपदे इति नास्ति खलु न पा धातु उपसर्गः नास्ति चेदपि पिब इति आदेशः भवति खलु सप्रत्ययपरे एव प्रत्ययः नास्ति क प्रत्ययस्य विधानम् अस्ति किल न अतः सूत्रं रचितम् इति पिब इति न आवश्यकं पः इति आवश्यकम् अस्ति इति कृत्वा न परन्तु अत्र श इति प्रत्ययः कथं लभ्यते इति अपि प्रश्नः अस्ति खलु इत्युक्ते पाग्राद्मादेदृशः इत्यत्र तु पादिभ्यः धातुभ्यः उपसर्गे उपपदे इति अस्ति तत्र उपसर्गः उपपदरूपेण भवेत् अत्र तु अस्मिन् वार्तिके तु उपसर्गे उपपदे इति नास्ति खलु अतः पाग्राद्मादेदृशः इत्यस्य प्रसक्तिः एव नास्ति अत्र खलु
उपसर्ग उपपदे अस्ति सत्यम् उपसर्गः नास्ति किल अत्र तर्हि अस्य वार्तिकस्य प्रयोजनं किमर्थं भगिनि अस्य वार्तिकस्य किमर्थं प्रयोजनम् इत्युक्ते अत्र सुराशीद्वोः इत्यत्र इदं वार्तिकमेव नास्ति चेत् किं भवति इति कोऽपि वदतु इत्युक्ते कर्मणि अण् इत्यनेन अण् भवितुम् अर्हति वा सुरां पिबति इति कर्मणि अण् इत्यनेन अण् भवितुम् अर्हति सत्यम् अण् भवति चेत् तत्र अण् भवति चेत् सुरापः इति रूपं न लभ्यते सुरापा इति रूपं लभ्यते सुरापा इति लभ्यते सत्यं सत्यं खलु तर्हि अण् न भवेत् तर्हि इदानीं तत्र अत्र अस्माकं प्रासङ्गिकसूत्रमस्ति गापोष्टक् इति सूत्रं तत्र कुत्रचित् प्रतिध्वनिः भगिनी सुपिस्थः इत्यनेन पादैः पिबति इति पादपः इति भवति तत्र कप्रत्ययः विधीयते तत्र तु सुबन्ते उपपदे आकारान्तेभ्यः धातुभ्यः कप्रत्ययः खलु आम् सुपिस्थः इति भवितुमर्हति न सुपिस्थः इत्यत्र कर्मणि उपपदे इति नास्ति खलु कर्मणि उपपदे इति नास्ति सुपिस्थः इत्यत्र केवलं सुबन्ते उपपदे अतः सुपिस्थः इत्यस्य प्रसङ्गः नास्ति अत्र इत्युक्ते तत्र अत्र अत्र सूत्रं यदस्ति अस्माकं गापोष्टक् इति सूत्रे अत्र कर्मणि उपपदे इति उक्तं कर्मणि उपपदे इत्यनेन यत्किमपि उपपदं भवितुम् अर्हति खलु कर्मणि उपपदे इत्युक्ते यत्किमपि उपपदं भवितुम् अर्हति तर्हि यत्किमपि उपपदं भवितुम् अर्हति चेत् तत्र कप्रत्ययः टक् प्रत्ययः भवति इति सूत्रस्य अर्थः तर्हि अत्र सुराशीद्वोः पिबतेः इत्यत्रापि टक् प्रत्ययः एव भवेत् न वा आं सत्यं भगिनि तदेव परन्तु भवति चेदपि रूपसिद्धिः भवति किल भवति चेदपि रूपसिद्धिः कथं भवति यतोहि टक् प्रत्ययः अस्ति चेत् टिड्ढाणे इत्यनेन तत्र नीप् प्रत्ययः भवेत् तदानीं सुरपि इति रूपं लभ्यते सुरपः इत्यपि रूपं लभ्यते खलु सुरापः लभ्यते किल सुरापा टक् तस्मात् न इदानीं टक् प्रत्ययात् पूर्वम् अन्यत् किमपि अस्ति वा यतोहि अत्र तु गापोष्टक् इत्यत्र गायतेः पिबतेः धातुः इत्यत्र उक्तमस्ति कर्मणि उपपदे यत्किमपि उपपदं भवतु तर्हि इदानीम् आतोनुपसर्गे इति सूत्रेण किम् उच्यते आतोनुपसर्गे इत्यनेन अनुपसर्गे उपपदे अकारान्तेभ्यः धातुभ्यः कप् प्रत्ययः भवति इति उक्तं खलु सत्यं तर्हि आतोनुपसर्गे इत्यनेन कप् प्रत्ययः अपि भवितुम् अर्हति अत्र यदि प्रत्ययः भवति तत्र रूपं सुरापि इति रूपं न भवति किल तदानीं सुरापि इति रूपं न लभ्यते अस्तु सुरपि इति रूपं न लभ्यते तत्र इत्युक्ते सामान्यतया आकारान्तेभ्यः धातुभ्यः विशिष्टसूत्रमस्ति कर्मणि उपपदे आकारान्तेभ्यः धातुभ्यः कप् प्रत्ययः अतः अत्र सर्वेभ्यः आकारान्ते धातुभ्यः कप् प्रत्ययः भवेत् खलु आं सत्यं भगिनि तर्हि इदानीम् उत्सर्गसूत्रमस्ति आतोनुपसर्गे कः इति उत्सर्गसूत्रमस्ति खलु तर्हि इदानीं गा धातुः पा धातुः अपि आकारान्तधातवः आकारान्तधातुद्वयं
तर्हि तत्रापि आत्मनुपसर्गे इत्यनेन क प्रत्ययः भवेत् खलु, परन्तु तद् प्रबाद्य अत्र गापोष्टक् इति सूत्रेण टक् प्रत्ययः भवति इति उक्तं। तत्र यद् किमपि उपपदं भवति चेदपि टक् प्रत्ययः भवेत्। तर्हि इदानीं सुरां पिबति अनन्तरं सीदुं पिबति, तत्रापि टक् प्रत्ययः एव भवेत्, तदा एव रूपसिद्धिः भवति किल, नो चेत् तत् रूपम् एव न। तर्हि तत्र सूत्रं परिवर्तनीयमस्ति भगिनी भवत्याः पाघ्राम अथवा ते तद् जानामि तद् परिवर्तयामि। इदानीं तत् भवेत्, तद् आतोलोपेति च प्रसक्ति भवति, आकारस्य लोपः भवति, तो सुरपि इति भवति, सुराप् इति न आगच्छति तत्र। अतः सुरा इति शब्दः अस्ति खलु, सुरां पिबति, सुरपि न, सुराम् इति तत्तु अस्ति एव, पादातोः आकारस्य लोपः भवति, अतः सुरपः सुरापः, तत्र तु क्लेशः नास्ति। तत्र काशिकायां किम् उक्तम् इति चेत् पिबतेः उपपदान्तस्य निवृत्त्यर्थमाह इत्युक्ते अन्यानि उपपदानि न भवन्तु, केवलं सुरा अनन्तरं शीदु, यदि इदं वार्तिकं नास्ति तदानीं तत्र अन्यत् यत्किमपि उपपदं भवितुमर्हति तदानीं धातुतः टक् प्रत्ययः भवति, परन्तु ताट्शीलार्थे केवलं सुराशब्दः शीदुशब्दः अस्ति चेदेव पादातुतः टक् प्रत्ययः भवति। यतोहि अत्र पूर्वम् अत्र पश्यतु, पूर्वं तत्र गाधातोः उदाहरणानि दत्तानि, शक्रगी अनन्तरं सामगी, इदानीम् एतावता पादातोः उदाहरणं न दत्तं। तर्हि पादातोः यत्किमपि उपपदम् अस्ति चेत् तत्र टक् प्रत्ययः भवति इति नास्ति, परन्तु केवलं सुरा शीदु इति शब्दद्वयं वर्तते चेदेव टक् प्रत्ययः भवति इति वक्तुं वार्तिकमस्ति। स्पष्टमस्ति भगिनि। केवलं एते द्वौ शब्दौ कृते एव तत्र एतत् वार्तिकं रचितम् इति प्रायः समीचीनम् इति एव तत्र अन्य उपपदानां निवृत्त्यर्थम् अत्र वार्तिकमस्ति। यदि इदं वार्तिकं नास्ति तर्हि यत्किमपि पदं भवति तर्हि तत्र टक् प्रत्ययः पादातुतः भवितुमर्हति। सूत्रे तु कर्मणि उपपदे अनुपसर्गे टक् प्रत्ययः भवति, पादातुतः गाधातुतः इति उक्तं। गाधातोः रूपाणि यत्र यत्र कुत्रापि भवितुमर्हति, शक्रं गायति, सामं गायति इत्यादिकं, परन्तु पादातुतः टक् प्रत्ययः सर्वत्र भवति वा, यत्किमपि उपपदम् अस्ति चेत् भवति वा इति चेत् न, तथा नास्ति। केवलं सुरा अनन्तरं शीदु इति उपपदं वर्तते चेत् एव तत्र टक् प्रत्ययः भवति पादातुतः। स्पष्टमस्ति खलु इदानीम्? आम् स्पष्टमस्ति भगिनि, समीचीनमस्ति। तदेव अहं लेखिष्यामि अत्र। इति अत्र तु बहु चिन्तनं करणीयं। कृदन्तप्रकरणं तु बहु क्लिष्टः अस्ति। तर्हि अत्र पाग्राद्मादेदृशः इत्यस्य प्रसक्तिः एव नास्ति, यतोहि तत्र तु उपसर्गे उपपदे इति अस्ति। इत्युक्ते तत्र कर्मणि उपपदम् इति नास्ति, अत्र तु कर्मणि उपपदम् इति अपेक्षितं। तर्हि यत्किमपि कर्मणि उपपदम् इति नास्ति, परन्तु केवलं सुरा शीदु इति उपपदे सत्येव, द्वये सत्येव पादातुतः टक् प्रत्ययस्य विधानं भवति, न तु अन्येषाम् उपपदानाम्। अपि च केवलं पिबति इति धातोः विषये एव, तदेव पादातोः इति उक्तं खलु, पादातोः सुरा तथा शीदु इति उपपदद्वये सत्येव पादातुतः टक् प्रत्ययस्य विधानं
भवति न तु अन्येषाम् उपपदानाम्। अपि च अन्येषां धातूनाम् अपि सुरा अपि शीध्वन्योः तक् प्रत्ययः न विधीयते, तदपि समीचीनमेव खलु? न, अन्येषां धातूनां चिन्तनमेव नास्ति अत्र। अत्र अस्ति भगिनि, तत्र पश्यतु। न पिबते किं सुरां पाति इति सुरपा इति भवति। एकक्षणम् अग्रे मा गच्छतु, एकक्षणम्। अत्र गापोष्टक् इति सूत्रे अन्येषां धातूनां विवरणम् अस्ति वा? गापोष्टक् इत्यत्र कयोः धातोः विवरणमस्ति? गा धातुः पा धातुः एव खलु? तर्हि अन्ये धातवः सन्ति चेदपि टक् प्रत्ययः न भवति इति किमर्थं वक्तव्यं तत्? अत्र तु केवलं गा धातुः पा धातुः एव विषयचिन्तनं न वा? भवती किम् उक्तवती खलु? न, भवती किम् उक्तवती तद् अवगन्तुम् अहं प्रयत्नं करोतु। पाति इत्यत्र कः धातुः? न, पा इति तत्रापि भवति खलु? पाति इति तिङन्तपदम् अस्ति खलु? किमर्थं तस्य विषये चिन्तनं? तत्तु अग्रे वयं पश्यामः। तिङन्तपदम् अस्ति पाति इति, किमर्थं तस्य चिन्तनम्? अस्तु, न, भवत्याः प्रश्नस्य संशयस्य उत्तरं लब्धं वा? अहं भवत्याः प्रश्नः कः इति अवगन्तुं प्रयते। तत्र काशिकायां लिखितमस्ति सुराशीध्वोर् इति किम्? तत्र तदग्रे पश्यामः भगिनि। तद् न दृष्टं खलु? तदग्रे अस्ति, तदानीं चिन्तनं कुर्मः। तद् न दृष्टम्। अत्र तु इदानीं वार्तिकस्य विषये चिन्तनम्। अस्तु, एतावता स्पष्टमस्ति वा? किमर्थं सुराशीध्वोः पिबतेः इति वक्तव्यम् इति वार्तिकम् इति चेत् तत्र केवलं सुरा इति उपपदं वर्तते, कर्मणि उपपदम्, अनन्तरं शीधु इति कर्मणि उपपदं वर्तते चेत् एव पाधातुतः टक् प्रत्ययस्य विधानं भवति, न तु अन्यथा। यतोहि सूत्रे तथा न उक्तं, कर्मणि उपपदे इति एव उक्तं। तर्हि यत्किमपि कर्मपदम् उपपदरूपेण विद्यते चेत् पाधातुतः टक् प्रत्ययः स्यात्, परन्तु तथा नास्ति वस्तुतः। केवलं सुरा शीधु इति वर्तते चेत् एव भवति इति वक्तुं वार्तिकम्। भगिनी, अन्यः प्रश्नः अपि अस्ति। यदि ताच्छील्यार्थे अस्ति तर्हि तत्र निनिप्रत्ययः अपि भवितुम् अर्हति? न, ताच्छील्यार्थे नास्ति। तत्र ताच्छील्यार्थे नास्ति अत्र न। मया परिष्क्रियते तत् सर्वं, मया इदानीं परिष्क्रियते। ओ एवं वा? अस्तु अस्तु, तद् त्यक्तव्यं। तद् यद् लिखितं तद् दोषाय अस्ति, तद् परिष्करणीयम्। इदानीं सम्पूर्णतया चिन्तनं जातम्। अत्र पश्यतु, इदानीं पश्यतु भगिनी। पिबतेः इति कथं वदति? टिपानिर्देशः पिबतेः पाधातुः। न, गापोष्टक् इति सूत्रे तत्र पिबति इति एव उक्तम् इति कथं जानीमः? पा इति तु पाति इत्यपि भवितुम् अर्हति खलु? तदेव मम प्रश्नः। तदनन्तरं पश्यामः। तत्र प्रश्नः किमर्थं पाधातुः इत्युक्ते पिबति इत्यस्य एव इति, पिबति एव इति किम् इति भवत्याः प्रश्नः पुनः अग्रे यदुक्तं तस्य विषये एव अस्ति, जानामि। किमर्थं पिबतेः इति तत्र एव तत्र जलसार्थक्यम् अस्ति खलु। पिबतेः इति किम् अग्रे अस्ति खलु, तदानीं वयं पश्यामः। प्रश्नः समीचीनः, परन्तु अग्रे पश्यामः। अस्तु, एतावता स्पष्टं चेत् अग्रे वयं गच्छामः। तत्र किमस्ति? वंशी भगिनी समापयतु। सुरां पिबति इति सुरापः। सुरां पिबति इति सुरापः, सुरापी इति अस्ति। शीधुं पिबति इति शीधुपः, स्त्रीलिङ्गे शीधुपी इति भवति। यतोहि तत्र तत्र आतोनुपसर्गे इति सूत्रेण तत्र
कप् प्रत्ययः भवितुमर्हति, परन्तु तं सूत्रं प्रभाद्य अनेन सूत्रं प्रभाद्य तत् सूत्रं प्रभाद्य सुरा अपि च शिधु एते उपपदे यदा स्तः तर्हि पिब पाधातुतः टक् प्रत्ययस्य विधानम् एव भवेत् इति कारणात् अस्य वाटिकस्य निर्माणं जातं भगिनि। समीचीनं वा? अग्रे अन्ये कोऽपि पठन्ति वा तत्र? अग्रे पठतु अग्रे अपि। सुराशीद्वोः इति किम्? सुराशीद्वोरिति किम्? क्षीरपा ब्राह्मणी यदि सुरां न पिबति अपि तु क्षीरं पिबति तर्हि इयम् नीप् प्रत्ययस्य विशेषनियमः न प्रवर्तते। तत्र सामान्यनियमम् एव आ इति भवति। सामान्यनियमेन आ इति भवति। अतः क्षीरपी न भवति अपि तु क्षीरपा ब्राह्मणी। अस्तु, क्षीरपा ब्राह्मणी दुग्धं पिबन्ति ब्राह्मणी इति रूपं भवति। अस्तु, सुराशीध्वोरिति किम्? अत्र वाटिके सुराशीध्वो इति किमर्थम् उक्तम् इति अपि प्रश्नः अस्ति। उदाहरणमस्ति क्षीरपा ब्राह्मणी इति उदाहरणं। यदि ब्राह्मणी इत्युक्ते महिला, ब्राह्मणमहिला इत्यस्य उद्देशः अस्ति अत्र। यदि सुरां न पिबति ब्राह्मणमहिला परन्तु क्षीरं पिबति तर्हि तत्र नीप् प्रत्ययस्य विशेषनियमः न प्रवर्तते। नीप् प्रत्ययः तु तिष्ठाणै इति सूत्रेण भवति। तत्र तु टिक् प्रत्ययः टक् प्रत्ययः भवति, तस्मात् एव तत्र नीप् प्रत्ययः भवति। परन्तु अपि तु केवलं तस्याः रक्षणं करोति। यदि क्षम्यतां, तत्र सामान्यनियमेन आ इति भवति। आ इति कथं भवति भगिनि? आ इति प्रत्ययः सुराशीद्वोः वक्तव्यम् इति उक्तं खलु, तर्हि सुराशीद्वोः एव टक् प्रत्ययस्य विधानं। ओके, क्षम्यताम्, उत्सर्गरूपेण टाप् प्रत्ययः भवति इति कारणात् समीचीनं। नीप् प्रत्ययः न भवति, अतः तत्र उत्सर्गसूत्रम् अस्ति तु टाप् प्रत्ययः। अतः विषयस्य चिन्तनात् पूर्वम् उत्सर्गरूपेण सूत्रं किं भवति, तत्र कः कृत् प्रत्ययः भवति? अस्तु भगिनि, क्षीरापा इति तु आकारान्त उपपदमस्ति। आकारान्त उपपदे तत्र कुत्र अस्ति आकारान्त उपपदं? क्षीरपा इति अस्ति। क्षीरं पिबति, तत्र क्षीरं योगः पादातुः, पादातुः भवति। पादातुतः कः प्रत्ययः भवति भगिनि? क्षम्यतां, भवत्याः ध्वनिः मध्ये न श्रूयते। कः प्रत्ययः भवति इति मम प्रश्नः। पादातुतः तत्र तत्र टक् एव भवति किल? पिबतेः सामान्य टक् न भवति, यतोहि वार्तिकेन किम् उक्तं? सुरा अपि च शीदु इति अस्ति चेदेव टक् भवति। अस्तु, तर्हि तत्र तु कर्मणि अण् इति भवति वा? तर्हि तत्र भगिनि न आतानु उपसर्गे कः? आतोनुपसर्गे कः? आकारान्तधातुः न। क्षम्यतां, क्षीरम् इति पश्यन्ति अस्ति। क्षम्यतां, पाधातु आकार आतोनुपसर्गे इत्यनेन तत्र क प्रत्ययः भवितुम् अर्हति, परन्तु तत्र भवति। अतः तत्र क्षीरं योगः पा योगः क प्रत्ययः भवति। तर्हि क प्रत्ययः भवति चेत् तत्र क्षीरपा इति तत्र आकारस्य लोपः भवति। आतो लोप इति च इत्यनेन आकारस्य लोपः। क्षीरपः इति पुल्लिङ्गे रूपं लभ्यते। क्षीरपः। तदनन्तरं किं भवति इति चेत् तत्र स्त्रीलिङ्गे तत्र टिढाणे इति सूत्रेण नी प्रत्ययः न भवति, यतोहि इदानीं टक् प्रत्ययस्य विधानं नास्ति, परन्तु क प्रत्ययस्य विधानं। क प्रत्ययस्य विधानं क्षीरप इति अकारान्तशब्दः अस्ति। अकारान्तशब्दः
तत्र टाप् प्रत्ययस्य क्षीरपा। आम् आम् आं भगिनि समीचीनं। क्षीरपः अपि च क्षीरपा इति रूपद्वयं भवति। क्षीरपी इति न भवति। यदा सुरापी इति रूपं जातं तद् न भवति। क्षीरपा ब्राह्मणी इति भवति। दुग्धं पिबन्ति ब्राह्मणी इति रूपं भवति। परन्तु अत्र पुल्लिङ्गस्य चिन्तनं आवश्यकं वा? यतोहि ब्राह्मणी इति अस्ति न भगिनि, परन्तु ब्राह्मणः इति भवति। तस्य चिन्तनम् अनावश्यकं, परन्तु पुल्लिङ्गे रूपं कथं लभ्यते तदानीमेव टाप् प्रत्ययस्य योजनं कर्तुं शक्यते खलु। इत्युक्ते प्रातिपदिकस्य निर्माणं मया कृतं। प्रातिपदिकस्य निर्माणं कृत्वा क्षीरप इति प्रातिपदिकम्। इदानीं क्षीरपः इति मास्तु चेदपि क्षीरप इति प्रातिपदिकं। तर्हि क्षीरप इति प्रातिपदिकात् टाप् प्रत्ययस्य योजनात् क्षीरपा इति रूपं लभ्यते। सत्यम्, अस्तु, अवगतं भगिनि, क्षम्यताम्, ईषत् भ्रमः जातः। नास्ति नास्ति चिन्ता। अत्र इत्युक्ते तत्र लेखनशैली सर्वं न दीयते। दत्तं तत्र किमपि न दत्तं। तत्र क्षीरपा ब्राह्मणी सुराशीद्वोः इति किम् इति उक्त्वा क्षीरपा ब्राह्मणी इति दत्तं। तदानीम् अस्माभिः चिन्तनीयं किमर्थं वार्तिके सुराशीद्वोः इति दत्तम् इति चेत् सुराशीद्वोः एव टक् प्रत्ययः भवति पादातुतः, अन्यथा न भवति। अत्र तु क्षीरम् इति अस्ति, क्षीरं तु सुरा नास्ति, शीदु नास्ति, अतः अत्र टक् प्रत्ययस्य विधानं न भवति। तर्हि टक् नास्ति चेत् उत्सर्गसूत्रेण तत्र कप्रत्ययः एव भवेत्। कप्रत्ययः भवति चेत् क्षीरप इति प्रातिपदिकम्। इदानीम् अकारान्तः ह्रस्व अकारान्तप्रातिपदिकम्, अपि च तत्र प्रत्ययः आसीत् कप्रत्ययः, तेन तत्र नी प्रत्ययः न भवितुम् अर्हति। टिड्ढाणे इति सूत्रेण नी प्रत्ययः न भवितुम् अर्हति। ह्रस्व अकारान्तप्रातिपदिकम् अस्ति चेत् सामान्यतया टाप् एव भवति। अतः क्षीरपा ब्राह्मणी इति अस्ति। तदर्थं तत्र वार्तिके सुराशीद्वोः इति दत्तं। यदि वार्तिके सुराशीद्वोः इति न दत्तं तदानीं यत्किमपि उपपदमस्ति तत्र टक् प्रत्ययः भविष्यति। परन्तु तत्र वस्तुतः सूत्रे एवं लेखनीयम् आसीत्। गापोष्टक् इत्यत्र पादातोः विषये सुराशीद्वोः इत्यपि लेखनीयम् आसीत्, तद् न दत्तं। तदर्थं वार्तिकं। तर्हि वार्तिकस्य दलसार्थक्यम् इदानीं साधितं। सुराशीद्वोः नास्ति चेत् पादातुतः टक् प्रत्ययस्य विधानं न भवति चेत् उत्सर्गसूत्रेण अतोनुपसर्गे कः इत्यनेन कप् प्रत्ययः एव भवति। अवगतं वा? आमाम्, अवगतं भगिनि, अवगतं, स्पष्टमस्ति। अस्तु, तर्हि इदानीं किञ्चित् अग्रे गच्छामः। तत्र विजयलक्ष्मी भगिनी, भवत्याः उत्साहः अत्र अस्ति, पठतु। अस्ति वा? आम्, श्रूयते वा? न श्रूयते? श्रूयते भगिनी। ओ अस्तु, भवत्या न श्रुतवती, अतः पुनः पृच्छति। आमां, पठतु। पिबतेर् इति किं? सुरां पाति इति सुरपा, पा इति धातुद्वयम् अस्ति। अतः एकः तु पा पाने, अपरः च पा रक्षणे। यदि काचित् नारी सुरां न पिबति अपि तु केवलं तस्याः रक्षणं करोति तर्हि अत्र पान् अभावात् ई प्रत्ययः न भवति। तत्र रक्षार्थे आ भूत्वा सुरापा मदिरायाः रक्षिका नारी इति रूपं सिद्ध्यति। अतः वार्तिके केवलं पिबतेः इति किमर्थं लिखितम् अस्ति इत्यस्य अत्र दलकृत्यम् इति वा भगिनि? दलकृत्यं दलकृत्यम् अस्ति। अतः पा इति धातुद्वयं वर्तते, पाने अपि च पा रक्षणे इति। अत्र वार्तिकं किं वदति? सुरा अपि च शीध्वोः पिबतेः इति अर्थे पा धातुतः एव किम् उत्सर्गसूत्रं
भवति आतोनुपसर्गे कः इति अन्यथा न भवति अन्यथा तु टक् प्रत्ययः एव विधीयते इति लिखितमस्ति अतः पिबतेः इति वार्तिके किमर्थं लिखितम् अस्ति इत्यस्य दालकृत्यमत्र सुरां पाति इति सुरापा तत्र यदि काचित् महिला सुरां न पिबति केवलं रक्षणार्थं तत्र पाति तर्हि तु सुरापा इति एव रूपं सिद्ध्यति न तु सुरापी इति रूपं तदेव खलु भगिनि सम्यक् सम्यक् तदेव इदानीं तत्र भवत्याः संशयः निवारितः वा आं भगिनि समीचीनं समीचीनं तर्हि पाधातुः इत्युक्ते पिबति इत्येव अर्थः किमर्थम् इति चेत् अन्यः सुरां पाति इत्यत्र चेत् तत्र रूपं भिन्नमस्ति सुरापा न तु सुरापि सुरापा इति तत् कथं प्राप्यते इति चेत् तत्र क प्रत्ययः भवति न तु टक् प्रत्ययः अत्र पाधातुः एव अस्ति ओके तर्हि इदानीम् अग्रे धन्यवादः भगिनी इदानीम् अग्रे किमस्ति तत्र उषा भगिनी पठतु अनुपसर्गे अनुपसर्गः इत्येव शक्रसंगायः सामसंगायः यदि वयम् अत्र सम् इति उपसर्गं योजयामः धातोः पूर्वं तर्हि रूपं परिवर्तते तदा टक् प्रत्ययस्य स्थाने घञ् प्रत्ययः भवति अनुपसर्गः इत्येव शक्रसंगायः शक्रसंगायः शक्र कर्मणि उपपदम् अस्ति संगायः गा धातु आय इति घै धातु पश्यतु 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 अत्र सूत्रे अनुपसर्गे कर्मणि उपपदे अनुपसर्गे तर्हि उपसर्गः धातुतः धातोः पूर्वम् उपसर्गः वर्तते चेत् तदानीं टक् प्रत्ययस्य विधानं न भवति टक् प्रत्ययस्य विधानं न भवति टक् इत्यनेन अस्तु अस्तु सो उपसर्गः अस्ति धातोः पूर्वम् उपसर्गः अस्ति चेत् संगायः इति भवति इत्यनेन अण् प्रत्ययः वा कर्मणि अपि अस्ति अण् प्रत्ययः अपि न भवति तत्र उपसर्गे अनुपसर्गे तत्र धातोः पूर्वं भगिनी एकक्षणं भगिनि एकक्षणं कर्मणि अण् इत्यत्र कर्मणि उपपदे धातुतः अण् प्रत्ययः तर्हि धातोः पूर्वम् उपसर्गः भवेत् इति नास्ति तत्र नियमः ओके तर्हि धातुतः अण् प्रत्ययः भवति अत्र तु इत्युक्ते तस्मिन् सूत्रे कर्मणि अण् इति सूत्रे धातोः पूर्वम् उपसर्गः भवतु वा नास्ति वा तत्र तात्पर्यं नास्ति सूत्रे अतः तत्र अस्मिन् सूत्रे किम् उक्तं कर्मणि अनुपसर्गे इति वर्तते तर्हि अनुपसर्गे भवति अनुपसर्गः धातुः अनुपसर्गः भवेत् उपसर्गः पूर्वं न भवेत् उपसर्गपूर्वकः अस्ति चेत् तत्र टक् प्रत्ययस्य विधानं न भवति तर्हि अन्य कोऽपि प्रत्ययः भवति तर्हि संगायः इति रूपं लभ्यते अन्य कोऽपि प्रत्ययः ओके यदि वयं गै वा भवतु अन्यः कोऽपि प्रत्ययः यतोहि कर्मणि अण् इति सूत्रे अनुपसर्गे इति अस्ति वा तत्र अनुपसर्गे इति न दत्तम् अनन्तरमेव सूत्रमस्ति आतो अनुपसर्गे बट् कर्मणि अण् तत्र तर्हि अण् प्रत्ययः भवितुम् अर्हति अत्र शक्रसंगायः इत्यत्र अण् भवितुम् अर्हति घञ् अथवा अण् अण् भवितुम् अर्हति रूपम् इत्यनेन मया चिन्तितम् अण् इति अण् इति एव अण् अथवा घै अण् अस्ति चेदपि तत्र किम् अस्ति युकागमः आतो युक् चिन् कृतोः इत्यनेन युकागमः भवितुम् अर्हति अतः गायः अस्तु यदि वयम् अत्र सम् इति उपसर्गं योजयामः धातोः पूर्वं तर्हि रूपं परिवर्तते ओके तदा टक्
प्रत्ययस्य स्थाने घञ् प्रत्ययः भवति अण् अथवा घञ् अण् अथवा घञ् ओके अस्तु शक्रं सङ्गायति इति शक्रसङ्गायः न तु शक्रसङ्गः शक्रसङ्गः इत्यस्य कृते घञ् खलु अर्कप्रत्ययः शक्रसङ्गः इत्यत्र टक् प्रत्ययः न तु शक्रसङ्गः इति यदा उक्तं तत्र टक् प्रत्ययस्य विधानं नास्ति सूत्रे टक् प्रत्ययः इति दत्तं विद्यानेन टक् प्रत्ययः नास्ति इति अस्तु शक्रसङ्गायः ओके सामसङ्गायति इति सामसङ्गायः न तु सामसङ्गः अत्रापि टक् नास्ति सङ्गायः सामसङ्गायः अस्तु समीचीनं तर्हि अत्र सूत्रे अनुपसर्गे इति वर्तते इति कृत्वा उपसर्गः धातोः पूर्वं वर्तते चेत् टक् प्रत्ययस्य विधानं न भवति तावदेव अत्र महत्त्वम् ओके तर्हि अन्य कोऽपि प्रत्ययः भवति अण्वा यत्किमपि भवतु तत्र अस्माकं प्राधान्यं नास्ति तर्हि इदानीं धन्यवादः भगिनी इदानीम् अग्रे गच्छामः सरला भगिनी अग्रे पठति वा हरतेरनुद्यामने च अनुद्यमने च हरतेः अनुमद्यमनेच् अनुद्यमनेच् मनेच् हरतेः अनुद्यमनेच् अस्तु हरते धातो इति स्थिपा निर्दिष्टमस्ति हरते धातो अनुद्यमने not lifting or raising something up physically वर्तमानात् कर्मणि उपपदे अच् प्रत्ययः भवति अणोः अपवादः अद्यमनम् उद्यमनम् क्षम्यताम् उद्यमनम् उत्क्षेपणम् हरते धातो हरते इति हृ धातुतः हरते धातोः अनुद्यमने it means lifting or raising something up physically वर्तमानात् कर्मणि उपपदे तो इति निमित्तमस्ति कर्मणि उपपदे भवेत् अच् प्रत्ययः भवति उत्सर्ग सूत्रमस्ति कर्मणि अण् उपपदे सति अण् प्रत्यय अत्र अण् नास्ति अत्र अच् प्रत्ययः विधीयते कर्मणि उपपदे हृ धातुतः अणोपवाद इति दत्तमस्ति अणोपवाद उद्यमनम् उत्क्षेपणम् अंशं तत्र तर्कसङ्ग्रहे अस्ति खलु भगिनि उत्क्षेपणम् अपक्षेपणम् आकुञ्चनं प्रसारणं गमनं कर्म भवति उत्क्षेपणम् अंशं हरति इति अंशहरः one who takes or inherits a share or portion अंशहरति इति अंशम् इति कर्मपदम् अस्ति हृ धातुतः हरः इति अच् प्रत्ययः विधीयते तो अत्र आर्धधातुप्रत्ययः इति प्रथमं हर् इति भवति अर् आगच्छति हर् योग अहर इति भवति हर सार्वधातुक आर्धधातुकयोनेन गुणः भवति तदनन्तरं हर् इति भवति हर भवति रिक्तहरः and here रिक्तं नाम स्टेट् अनुद्यमन इति किं भारहारः लिफ्टिंग इज इन्वॉल्व्ड रिक्तहर हियर तत्र रिक्तहर अनुद्यमनः इति किम् इति अग्रे भवेत् क्षम्यताम् रिक्तहर रिक्तं हरति इति अस्ति तत्र अपि रिक्तं हरति अच् प्रत्यय दत्तम् अस्ति रिक्तहरति समस्तपदं भवति अनुद्यमन इति किम् अनुद्यमने इति किम् अनुद्यमने इति अति सन्धि अस्ति अनुद्यमने इति किं भारहारः लिफ्टिंग इज इन्वॉल्व्ड इन इत्यस्य अर्थं किमस्ति अनुद्यमने इत्यस्य दलसार्थक्यं दत्तमस्ति तत्र भारहार तत्र घञ् प्रत्यय आगच्छति अनेन वृद्धिः भवति अथवा अण् अपि भवितुमर्हति अस्तु कर्मणि अनेन
अस्तु भारं हार तत्र अण् भवति तत्र वृद्धिः भवति तु अनेन हार आर् इति वृद्धिः भवति तु भारहार भवति किन्तु अस्मिन् सूत्रे अण् प्रबाद्य अच् प्रत्ययः अस्ति अतः वृद्धिः न भवति। समीचीनम्। अनुद्यमने एव सूत्रस्य कार्यं सूत्रेण अच् प्रत्ययस्य विधानं हृ धातुतः। तर्हि तत्र कर्मणि उपपदे हृ धातुतः अनुद्यमने इत्युक्ते लिफ्टिङ्ग् नाट् इन्वाल्व्ड् तदानीम् अच् प्रत्ययस्य विधानं भवति अणः अपवादः। परन्तु यत्र उद्यमनम् इत्युक्ते थ्रोयिङ्ग् अप्वर्ड्स् अथवा लिफ्टिङ्ग् तत्र उद्यमने अस्ति चेत् तदानीं तु अच् प्रत्ययस्य विधानं न भवति, तत्र उत्सर्गरूपेण अण् प्रत्ययस्य विधानं भवति। भारं हरति इति भारहारः, कुम्भं करोति इति कुम्भकारः, एवं भारं हरति इति भारहारः। समीचीनं, सम्यक्, धन्यवादः भगिनी। तर्हि इदानीम् अग्रे गच्छामः। किं शोभा भगिनी पठति वा अग्रे? आं भगिनि, तत्र तत्र रिक्तहरः इति अभवत् खलु भगिनि? रिक्तहरः भारहरः सर्वम् अभवत्, भारहारः इति अभवत् अग्रे। हा, अस्तु। भारहारः इति तत्र न दृश्यते। इदानीम् उक्तवती भारहारः अस्ति तत्र अत्र मया इदानीं परिष्कृतम्। अत्र एव अस्ति रिक्तहरः अनुद्यमन इति किं भारहारः, अत्र अग्रिम लैन् मध्ये न शृण्वती आसं, किन्तु अस्मिन् अहं किं जालस्थाने आसं, तत्र न दृश्यते सम्यक्तया इति। अस्तु, तर्हि रिक्तहरः इति अभवत् भगिनी। अच् प्रकरणे शक्ति लाङ्गलः, अच् प्रकरणे शक्ति लाङ्गलः अङ्कु याष्टि अङ्कुशः अस्ति वा? अङ्कुश याष्टि तोमर यष्टि। अस्तु भगिनी, जालस्थानात् पठामि, क्षम्यताम्। अच् प्रकरणे शक्ति लाङ्गल अङ्कुश यष्टि तोमर घट घटी धनुषु ग्रहेरूपसङ्ख्यानम् इति शक्ति लाङ्गल अङ्कुश यष्टि तोमर घट घटी धनुस् इति भवेत् वा धनुष् इति भवेत् वा तत्र भगिनि? सकारान्त वा शकारान्तः? शकारान्तः प्रायः शकारान्तप्रातिपदिकम्। न, वस्तुतः क्षम्यतां, तत्र सा एव अस्ति, तदनन्तरं धनुष् इति भवति, सकारान्त एव प्रातिपदिकं खलु, प्रथमविभक्त्यां श भवति। अस्तु, धनुस् इति एतेषु अष्टसु पदेषु कर्मवाचकेषु उपपदेषु सत्सु ग्रहधातोः अपि अच् प्रत्ययः भवति इति वक्तव्यम्। तत्र वार्तिकमस्ति, सकारान्तः एव भगिनि, धनुष् इति शकारान्तः एव। अस्तु, तर्हि तत्र इदानीं तत्र वार्तिकमस्ति अच् प्रकरणे इति उक्तत्वात् तत्र प्रकरणे इत्युक्ते यत्र अच् प्रत्ययस्य विधानं भवति तत्र सर्वत्र अस्मिन् प्रकरणे बहुत्र अच् प्रत्ययः भवति। आम्, प्रक्रियायां कस्यां स्थित्यां भवति भगिनि? तत्र अङ्गस्य सूत्रे अस्ति खलु भगिनि, अत्र अस्ति खलु सूत्रे अच् प्रत्ययस्य विधानं हृ धातुतः अच् प्रत्ययः। एवम् अच् प्रत्ययस्य विधानं बहुत्र भवति। अत्र केवलम् उपपदसमासस्य विषये मया गृहीतम्, अन्यत्रापि अच् प्रत्ययस्य विधानं भवति, अतः अच् प्रकरणम् इति उक्तं। यत्र यत्र अच् प्रकरणम् उक्तं तत्र यत्र यत्र अच् प्रत्ययस्य विधानं भवति तत्र सर्वत्र एतेषां शब्दानामपि ग्रहणं भवेत्। एतानि उपपदानि सन्ति चेदपि अच् प्रत्ययस्य विधानं भवति इति अर्थः। तर्हि तत्र किं एतेषां पदानाम्, एतेषु अष्टसु पदानां कर्मवाचकेषु उपपदे
उपपदेषु सत्सु ग्रहधातोः अपि अच् प्रत्ययः भवति इति वक्तव्यम्। कर्मणि उपपदे इत्यर्थः। कर्मसु उपपदेषु इत्युक्ते कर्मसु उपपदेषु सत्सु, कर्मसु उपपदेषु सत्सु इत्युक्ते यतोहि इदानीं कर्मणि अण् इति पठन्तः स्मः, अतः कर्मसु उपपदेषु उपपदमपि भवेत्, उपपदमेव तत्र कर्म भवति, तर्हि ग्रहधातोः विषये अपि अच् प्रत्ययः भवति इति वक्तव्यम् इति। यदा तत्र उपपदानि कर्मवाचक उपपदानि शक्ति लाङ्गल अङ्कुश यष्टि तोमर घट घटी धनुष् इति एतेषु ग्रह धातुना सह एतानि उपपदानि भवन्ति चेत् तत्र अच् प्रत्ययः भवति इति वक्तव्यम् इति वार्तिकम्। समीचीनं, सम्यक् अस्ति। तर्हि एकम् उदाहरणं स्वीकरोतु। हा, तर्हि तत्र अग्रे शक्तिग्रहः इति स्पेर् होल्डर् इति, लाङ्गलग्रहः प्लो होल्डर् इति भवति। तावत् पर्याप्तं, तावत् वदतु। तर्हि शक्तिग्रहः तत्र शक्ति इति उपपदमस्ति, कर्मपदमस्ति, तत्र कर्म अस्ति, शक्ति इति, तर्हि शक्तियोगः ग्रहधातुः। तत्र कार्याणि किं किम् इति न जानामि, तत्र शक्तिग्रहः केवलं वर्णमेलनं न, शक्तियोगः ग्रहधातुः इति शक्तिग्रहः इति भवति। लाङ्गलग्रहः इति लाङ्गलयोगः ग्रहधातुः लाङ्गलग्रहः इति, तत्र केवलं विसर्गः घै प्रत्ययः भवति अन्ते इति चिन्तयामि। न ग्रै नास्ति भगिनि, अत्र अच् प्रत्ययः इति उक्तं खलु, अच् प्रत्ययस्य विधानं वार्तिकेन अच् प्रत्ययस्य विधानं खलु इति भवति। ग्रह इत्यस्य ग्रह इति भवति अच् प्रत्ययेन, तदनन्तरं विसर्गः अपि दृश्यते। सुप्रत्ययस्य विधानं अस्तु, सुप्रत्ययस्य विधानं ससजुषुरुः इत्यनेन ऋत्वं तदनन्तरं विसर्गः भवति। अस्तु, इत्युक्ते अच् प्रत्ययस्य योजनेन प्रातिपदिकनिर्माणं भवति। लाङ्गलग्रह इति प्रातिपदिकम्। इदानीं पदं कथं वयं प्राप्नुमः इति चेत् सुप्रत्ययस्य विधानेन पदं भवति। सत्यम्। अस्तु, समीचीनं, धन्यवादः। इदानीं तत्र अरुणा भगिनी अग्रिम उदाहरणं स्वीकरोतु। नमस्कारः। अन्य उदाहरणमस्ति अङ्कुशः ग्रहः, एलिफेण्ट् टेमर्, यष्टिग्रहः स्टाफ् स्टिक् बेरर्। अत्र परिभाषायां पदानि अस्ति शक्ति लाङ्गल अङ्कुश यष्टि तोमर घटा घटी धनुषु प्रहरे उपसङ्ख्यानाम्। अत्र अधुना उदाहरणं दत्तम्। अङ्कुशः पदम् अस्ति चेत् धातुतः अच् प्रत्ययविधानेन अङ्कुशग्रहः भवति। तदेव यष्टिग्रहः अस्ति अत्र स्टाफ् स्टिक् बेरर् अन्यस्ति, तदेव पठामि भगिनि। तोमरग्रहः ए जेवलिन् थ्रोयर्, घटग्रहः ए पाट् होल्डर्, घटीग्रहः ए स्माल् पाट् होल्डर्, धनुर्ग्रहः स्माल् पाट् होल्डर् इति नास्ति, तत्रापि पाट् होल्डर् एव, स्माल् इति किमपि नास्ति, पाट् होल्डर् एव। धनुर्ग्रहः आर्चर्, सूत्रे च धार्यार्थे, सूत्रे च धारार्थे। अतः कुत्रचित् ध्वनिः अस्ति, पुष्पा भगिनी कृपया म्यूट् मध्ये भवतु।
सूत्रे च धार्यार्थे सूत्र इति कर्मपदे उपपदे सति अपि ग्रह धातोः अच् प्रत्ययः भवति यदि ग्रह धातोः धारणम् इति अर्थः सूत्रग्रहः होल्डिङ्ग् ए थ्रेड् सूत्रं धारयति इत्यर्थः सूत्रग्रहः one who handles or catches a string एव अन्यः अत्र भगिनी तावत् तावत् वदतु अत्र अच् टक् प्रत्ययः न भवति केवलम् अच् प्रत्ययः भवति किमर्थं टक् प्रत्ययस्य विषये वदति अत्र अच् प्रत्ययः एव भवति भगिनि पूर्वं अन्य हरते धातोः अत्र हरतेर् धातोः इति उक्तं हरतेर् धातोः अच् प्रत्ययः भवति इति उक्तं कर्मणि उपपदे एवं ग्रहधातोः अपि अच् प्रत्ययः भवति एतानि उपपदानि सन्ति चेत् शक्ति लाङ्गल अङ्कुश यष्टि तोमर इति अग्रे वदति तत्र सूत्रम् इति पदमस्ति चेदपि कर्मपदरूपेण सूत्रम् इति पदमस्ति चेदपि ग्रहधातुतः अच् प्रत्ययः भवति परन्तु ग्रहधातोः विशेष अर्थः धारणम् इत्यर्थः धारणम् इति अर्थे तदानीम् अत्र समासः भवति सूत्रं धारयति इति सूत्रग्रहः पठामि भगिनि इति एतावत् स्पष्टमस्ति वा इदानीं तत्र उमा भगिनी पठिष्यति ओके धन्यवादः धन्यवादः इदानीम् उमा भगिनी पठिष्यति एतावत् स्पष्टमस्ति वा तत्र ग्रहधातोः विषये अस्ति अस्तु उमा भगिनी अग्रे पठति वा पठामि भगिनि यदि ग्रहधातोः अर्थः धारणम् भूत्वा हस्तेन ग्रहणम् आकर्षणं टु फिसिकलि केच् इति भवति तर्हि अयम् अच् प्रत्ययस्य नियमः न प्रवर्तते ओके तदा सामान्यरूपेण अण् प्रत्ययः एव भवति येन रूपं दीर्घ ग्राहः इति भवति ओके अत्र ग्रस् धातोः धारण अर्थम् अस्ति चेत् हस्तेन ग्रहणम् आकर्षणम् इति भवति अयम् अच् प्रत्ययः नियमः न प्रवर्तते अण् प्रत्ययः एव भवति अण् प्रत्ययः दीर्घं भवति ग्रस् बिकम्स् ग्राह् इति भवति तर्हि सूत्रग्राहः इति रूपं लभ्यते समीचीनं सूत्रग्राहः इति रूपं तर्हि एतावता स्पष्टमस्ति वा पूर्वमपि वयं ग्रहधातुतः सूत्रं दृष्टवन्तः किं सूत्रं दृष्टवन्तः किं पदाशैरी बाह्य पदाशै बाह्य पक्ष एतेषु धातुतः क्यप् प्रत्ययः विधीयते तत्र अण् तत्र ग्रहधातुः इति नास्ति खलु तत्र कुत्र अस्ति ग्रहधातुः ग्रहधातुः इति अस्ति पदस्थाने अस्वरिणी बाह्यां पक्षे सति ग्रहे धातोः क्यप् प्रत्ययः भवति 131119 तत्र ग्रहेः धातोः ग्रहेः धातोः क्यप् प्रत्ययः ग्रह्याः सत्यं सम्यक् भगिनि समीचीनम् उत्तमं ग्रहधातुः एव आसीत् तत्रापि वसुदेव गृह्याः इदानीमेव मया उक्तम् आदौ वर्गस्य आदौ भिन्नानि पदानि दत्तमस्ति पद स्वैरी बाय पक्ष इति गृहधातोः भिन्न अर्थाः सन्ति तत्र अत्र तु गृहधातोः भिन्न भिन्न अर्थाः सन्ति अत्र तु गृहधातोः धारणं ग्रहणम् इति अर्थः अस्तु समीचीनं तत्र किमपि पुष्पा भगिनी वदति वा न श्रूयते भगिनी धन्यवादः भगिनी मया कर्तव्यम् अस्तु धन्यवादः भगिनी वदतु किं वदतु प्रश्नमस्ति अत्र सर्वे पुल्लिङ्गे किञ्चित् मैक् समीपे आगत्य वदतु भगिनी न श्रूयते अस्मि समीपे वदतु
वदतु। ग्रहः तत्तु सुप्रत्ययः पुल्लिङ्गे अस्ति। अन्य कोऽपि स्त्री ते सर्वे आकारः योजयति आगच्छति। अस्तु अस्तु तदेव। अस्तु भगिनी, अत्र विशेषरूपेण ग्रहधातोः चर्चा किमर्थम् अस्ति? सूत्रे ग्रहधातु अत्र वार्तिके ग्रहधातुः अस्ति खलु। किमर्थं ग्रहधातु वक्तव्यं? न, अच् प्रत्ययः केवलं हृधातोः विषये एव अत्र सूत्रे अस्ति। हरतेरनुद्यमने अच् इति उक्तं हृधातोः। अत्र अच् प्रत्ययः ग्रहधातुः अस्ति चेदपि भवति, परन्तु एतानि उपपदानि भवन्ति चेत् शक्ति लाङ्गल अङ्कुश इति एतानि उपपदानि भवन्ति चेत् तत्र ग्रहधातुतः अपि अच् प्रत्ययः भवति इति वक्तुं वार्तिकमस्ति। तदनन्तरं पुनः अग्रिमवार्तिकमस्ति सूत्रे च दार्यार्थे। तर्हि सूत्रमिति उपपदम् अस्ति चेदपि ग्रहधातुतः अच् प्रत्ययः भवति, परन्तु ग्रहधातोः विशेषः अर्थः अस्ति धारणार्थे। अत्र अनुद्यमने इति न आगच्छति वा? अनुद्यमने इति नास्ति न आगच्छति। अनुद्यमने इति नास्ति। इत्युक्ते अनुद्यमने इत्युक्ते अनुद्यमनम् इत्युक्ते किम् अस्ति तत्र लिफ्टिङ्ग् नाट् इन्वाल्व्ड्, परन्तु अत्र सर्वत्र लिफ्टिङ्ग् अस्ति खलु। स्पियर् होल्डर् इत्युक्ते स्पियर् लिफ्टिङ्ग् खलु, लव् होल्डर्। अतः अनुद्यमने इति नास्ति। उद्यम इत्युक्ते when you put in effort, परिश्रमः क्रियते। अनुद्यम इत्युक्ते नो परिश्रम इन्वाल्व्ड्, एवमेव खलु। अनुद्यमने यस्। अत्र वार्तिके अच् प्रकरणे शक्ति लाङ्गल इत्यादिकम् उक्त्वा गृहेः उपसंख्यानं तत्र अर्थस्य विवरणं न दत्तम्। अतः अनुद्यमने इति न अनुवर्तते। यदि अनुद्यमने इति अनुवर्तते वा इति एकवारं सूत्रे पुनः पश्यामि। तत्र इदानीं तत्र न अनुवर्तते इति एव चिन्तयामि, परन्तु अनुद्यमने इति प्रायः भवति, यतोहि घटग्रहः केवलं घटं तत्र फिट् भवति, तत्तु घटं किं लिफ्ट् कृत्वा किमपि न करोति, एवम् अर्थे अस्ति इति भासते। न, परन्तु अत्र स्पियर् होल्डर् इत्यत्र तु अनुद्यमने नास्ति खलु। स्पियर् होल्डर् इति पर्सन् नास्ति, स्पियर् होल्डर् इति स्टाण्ड् अपि भवितुम् अर्हति खलु। न, शक्तिग्रहः इत्युक्ते किम्? अत्र कर्त्रार्थे एव अस्ति खलु प्रत्ययः। कृत् प्रत्ययः कर्त्रार्थे अस्ति सामान्यतया, अत्र कर्त्रार्थे अस्ति। शक्तिग्रहः इति तत्र कश्चन पुरुषः नास्ति वा? भवितुम् अर्हति। अतः अत्र अनुद्यमने इति अत्र वार्तिके किमपि न उक्तम्, अनुद्यमने एव भवति इति। तत्र पुनः पश्यामि भगिनि, अनुद्यमने इति वार्तिके अपि अस्ति वा इति एकवारं पश्यामि, परन्तु नास्ति इति मन्ये। अस्तु, अत्रैव स्थगनं कुर्मः। धन्यवादः, नमस्कारः। धन्यवादः भगिनी, नमस्कारः। नमस्कारः।